वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृतेः परं राधेशं राधिकाप्राण वल्लभं वल्लवीसुतं राधासेवितपादाब्जं राधावक्षस्थलस्थितं राधानुगं राधिकेष्टं राधापहृतमानसं राधाधारं भवाधारं सर्वाधारं नमामि तं। राधाहृत्पद्ममध्ये च वसन्तं सततं शुभं राधासहचरं शश्वद् राधाज्ञापरिपालकं ध्यायन्ते योगिनो योगान् सिद्धा सिद्धेश्वराश्चयं तं ध्यायेत् सततं शुद्धं भगवन्तं सनातनं। सेवन्ते सततं सन्तो शेषब्रह्मेश संज्ञिकाः सेवन्ते निर्गुणं ब्रह्म भगवन्तं सनातनं। निर्लिप्तं च निरीहं च परमात्मानमीश्वरं नित्यं सत्यं च परमं भगवन्तं सनातनं। यं सृष्टेरादिभूतं च सर्वबीजं परात्परं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं। बीजं नानावताराणां सर्वकारणकारणं वेदवेद्यं वेदबीजं वेदकारणकारणं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं। गन्धर्वेण कृतं स्तोत्रं यः पठेत् प्रयतः शुचिः इहैव जीवन्मुक्तश्च परं याति परां गतिं। हरिभक्तिं हरेर्दास्यं गोलोकं च निरामयं पार्षदप्रवरत्वं च लभते नात्र संशयः। पार्षदप्रवरत्वं च लभते नात्र संशयः। इति श्रीराधाकृष्णस्तोत्रं सम्पूर्णम्।